महाभारतम् मैत्रेयस्य शापः। पाण्डवाः द्यूते पराजयं प्राप्य वनवासार्थं हस्तिनापुरतः प्रस्थितवन्तः। तैः सह द्रौपदी अपि प्रस्थितवती। इन्द्रसेनः इत्यादयः 14 सैनिकाः रथेन पाण्डवान् अनुसृतवन्तः। मध्ये मार्गं ते वर्धमानपुरनामकं ग्रामं प्राप्तवन्तः। तस्मिन् ग्रामे हस्तिनापुरतः आगतैः कैश्चित् युवकैः पाण्डवाः मिलिताः। ते युवकाः धर्मराजम् उक्तवन्तः, हे राजन्, अस्मान् सर्वान् विहाय भवन्तः मा गच्छन्तु, आत्मना सह अस्मान् अपि नयन्तु इति। तदा धर्मराजः उक्तवान्, भवन्तः सर्वे मम सहोदराः सन्ति। मम प्रार्थनां भवन्तः शृण्वन्तु। यस्य कस्यापि जन्मनः पापस्य कारणतः वयम् एतादृशीं परिस्थितिं प्राप्तवन्तः। वयं तु सर्वदा सर्वविधपरिस्थितिं सत्येन निष्ठया च सम्मुखीकुर्मः। भगवतः कृपा अस्मासु यावत् भवति तावत् भयं नास्ति। कालान्तरं सत्यमेव जयते इति वचनं जगते दर्शयिष्यामः। अस्माकं कष्टं दृष्ट्वा पितामहः भीष्मः, पितृतुल्यः धृतराष्ट्रः, अस्माकं माता कुन्ती च अतीव दुःखिताः सन्ति। भवन्तः सर्वे गत्वा तेषां सान्त्वनं कुर्वन्तु। तेनैव अस्माकं शुभं भविष्यति। भवन्तः बहुदूरतः आगतवन्तः, इतः परं हस्तिनापुरं गच्छन्तु इति। तावता विनयेन धर्मराजः यत् उक्तवान् तत् निराकर्तुम् अशक्ताः ते युवकाः पाण्डवानां श्लाघनं कुर्वन्तः हस्तिनापुरम् आगतवन्तः। अनन्तरं पाण्डवाः रथम् आरुह्य गङ्गातीरे अरण्यदिशि प्रस्थितवन्तः। सूर्यास्तसमये ते कस्यचित् वृक्षस्य समीपं गतवन्तः। तस्यां रात्रौ वृक्षस्य अधः एव शयितवन्तः च। परितः स्थितेभ्यः ग्रामेभ्यः अनेके जनाः तेषां दर्शनार्थम् आगतवन्तः। तेषां द्वारा पाण्डवाः विभिन्नाः कथाः श्रुतवन्तः। प्रातः एव पाण्डवाः गङ्गास्नानं कृत्वा अरण्यमार्गे अग्रे प्रस्थितवन्तः। तदा केचन ब्राह्मणाः धर्मराजम् उक्तवन्तः यत् वयमपि भवद्भिः सह अरण्यम् आगच्छामः इति। तदा धर्मराजः उक्तवान्, अहं मम अनुजाः च असहायकाः स्मः। यदा अस्माकं समीपे सम्पत्तिः आसीत् तदा अधिकं दानं कृतवन्तः, परन्तु इदानीम् अस्माकं परिस्थितिः शोचनीया अस्ति। मम सहोदराः अपि श्रान्ताः सन्ति, अतः फलम् आनयन्तु इति तान् अपि वक्तुं न शक्नोमि। एवं स्थिते भवतां सत्कारं योगक्षेमव्यवस्थां च कथम् अहं निर्वोढुं शक्नुयाम् इति। अस्माकम् आवश्यकतां वयम् एव पूरयिष्यामः। केनापि कारणेन भवतां कष्टं यथा न भवेत् तथा वयं व्यवहरिष्यामः। वयं तु भवतां सामीप्यं केवलम् इच्छामः इति ब्राह्मणाः उक्तवन्तः। तदा धर्मराजः स्वपुरोहितं धौम्यं पृष्टवान्, मुनिवर्य, एते ब्राह्मणाः अस्माकं कष्टे सहभागम् इच्छन्ति। एतान् अरण्ये कथं पोषयेम? भवान् कमपि उपायं सूचयतु इति। धर्मराज, अन्नम् आदित्यमयम् अस्ति। भवान् सूर्यस्य आराधनं कृत्वा तस्य साहाय्येन एतान् ब्राह्मणान् पोषयतु इति उक्त्वा
धौम्यः धर्मराजं सूर्यस्तोत्रम् उपदिष्टवान्। अनन्तरं धर्मराजः निष्ठया सूर्यस्य आराधनं कृतवान्। एतस्मात् सन्तुष्टः सूर्यः प्रत्यक्षः सन् धर्मराजाय एकं पात्रं दत्त्वा, धर्मराज, एतत् अक्षयपात्रम् अस्ति। द्रौपदी कन्दमूलादिभिः पाकं कृत्वा सकृत् अस्मिन् पात्रे स्थापयति चेत् 12 वर्षपर्यन्तम् आवश्यकः आहारः भवतां कृते, भवताम् अतिथीनां कृते च लभ्यते इति उक्त्वा अदृश्यतां गतः। धर्मराजः तत् अक्षयपात्रं द्रौपद्यै दत्तवान्। द्रौपदी शाकानां पाकं कृत्वा पात्रे स्थापितवती। तस्मात् सर्वविधः आहारः लभ्यते स्म। अनन्तरं पाण्डवाः गङ्गानदीतीरतः पश्चिमदिशि स्थितस्य अरण्यस्य द्वारा यमुनां दृशद्वतीं च तीर्त्वा सरस्वतीनदीतीरे स्थितं काम्यकवनं प्रविष्टवन्तः। काम्यकवनम् अतीव सुन्दरम्। तत्र अनेके मुनयः आसन्। यदा पाण्डवाः काम्यकवने आसन् तदा धृतराष्ट्रः विदुरम् आहूय, विदुर, पाण्डवानां वनवासगमनानन्तरं प्रजाः अस्मत्तः दूरे सन्ति। तेभ्यः कदाचित् अस्माकम् अपायः स्यात्। अतः तेषां मनः जेतुं कोऽपि उपायः अस्ति वा इति पृष्टवान्। महाराज, अर्थकामादीनां धर्मः एव मूलं भवति। भवान् धर्मेण सर्वान् पालयतु। शकुनेः द्वारा दुर्योधनः वञ्चनात् पाण्डवेभ्यः राज्यं स्वीकृतवान् अस्ति। भवतः पुत्रान् नाशयितुं पाण्डवानां सामर्थ्यम् अस्ति। सभायां दुःशासनस्य द्वारा द्रौपदीं भीमं च क्षमां याचयतु। तदा धर्मराजः अपि सर्वान् क्षाम्यति इति विदुरः धृतराष्ट्रम् उक्तवान्। विदुरस्य वचनात् कुपितः धृतराष्ट्रः, अन्येषां निमित्तं मम प्रियपुत्राय कष्टं न दास्यामि। अहं भवन्तं महता गौरवेण पश्यामि चेदपि भवान् पक्षपातं करोति। भवान् पुत्राणां हितं न इच्छति। भवतः चिन्तनं सर्वं निष्प्रयोजकम् अस्ति। भवतः वचनश्रवणेन मम अपि नाशः भविष्यति। भवान् सर्वदा पाण्डवानां श्लाघनं करोति। अतः भवान् तेषां समीपम् अन्यत्र कुत्रापि वा गच्छतु इति विदुरम् उक्तवान्। अनुक्षणम् एव विदुरः रथेन पाण्डवानां स्थानं काम्यकवनं प्रति प्रस्थितवान्। विदुरः यदा तत्र प्राप्तवान् तदा धर्मराजं परितः ब्राह्मणानां समूहः एव आसीत्। धर्मराजः विदुरं दूरात् एव दृष्ट्वा, द्यूते अस्माकम् आयुधानां पराजयः न जातः खलु? तानि जेतुम् एव पुनः द्यूतक्रीडार्थं शकुनिना दुर्योधनेन च विदुरः प्रेषितः स्यात्। अन्यथा विदुरः अत्र किमर्थम् आगच्छति? विदुरस्य आह्वानं वयम् अङ्गीकरिष्यामः इति दुर्योधनस्य उद्देशः स्यात्। अहं तु इतः परं द्यूतं न क्रीडिष्यामि। यतः अर्जुनस्य गाण्डीवस्य भवतः गदायाः च नाशः भविष्यति चेत् वयं पुनः राज्यं प्राप्तुं न शक्ष्यामः एव इति भीमम् उक्तवान्। तावता विदुरः समीपम् आगतवान्। धर्मराजः अन्ये सर्वे च उत्थाय तं नमस्कृतवन्तः। आसने तम् उपवेश्य आगमनस्य कारणं पृष्टवन्तः च। धृतराष्ट्रस्य प्रार्थनायाः अनुगुणम् एव अहं स्वाभिप्रायम् उक्तवान्। किन्तु तेन कुपितः धृतराष्ट्रः, गच्छतु
इति उक्त्वा मां प्रेषितवान् इति उक्तवान् विदुरः। तर्हि मम समीपे एव वसन् काले काले यथा योग्यं मार्गदर्शनं करोतु भवान् इति धर्मराजः विदुरम् उक्तवान्। विदुरः काम्यकवने पाण्डवैः सह वसति इति वार्तां धृतराष्ट्रः ज्ञातवान्। विदुरस्य अभिप्रायदानात् पाण्डवानां महान् लाभः भविष्यति इति जानन् धृतराष्ट्रः अचेतनः जातः। किञ्चित् कालानन्तरं सचेतनः सन् सः सञ्जयं पश्चात्तापेन उक्तवान्। सञ्जय, विदुरः भवतः अनुजः, सः मम स्नेहितः अपि। सः अतीव बुद्धिमान् अस्ति। मम कठोरवचनेन सः काम्यकवनं गत्वा पाण्डवैः सह वसन् अस्ति। तस्य अनुपस्थितौ अहं कार्यं कर्तुमेव न शक्नोमि। अतः भवान् इदानीम् एव गत्वा विदुरम् आनयतु इति उक्तवान्। सञ्जयः काम्यकवनं गत्वा विदुरं नेतुम् आगतवान् अस्मि इति धर्मराजम् उक्तवान्। अनन्तरं विदुरस्य समीपं गत्वा, महानुभाव, भवतः आगमनानन्तरं धृतराष्ट्रः अतीव दुःखितः अस्ति। भवन्तं नेतुम् अहं तेन प्रेषितः अस्मि। भवन्तं विना धृतराष्ट्रः न जीवेत्। अतः भवान् आगत्य तं रक्षतु इति उक्तवान्। मृदुहृदयः विदुरः धृतराष्ट्रस्य दुरवस्थां श्रोतुम् अशक्नुवन् धर्मराजस्य अनुमतिं स्वीकृत्य सञ्जयेन सह हस्तिनापुरम् आगतवान्। विदुरं दृष्ट्वा नितरां सन्तुष्टः धृतराष्ट्रः तम् आलिङ्ग्य, भवान् अत्यन्तं सज्जनः अस्ति। मम वचनानुसारं प्रत्यागतवान् अस्ति भवान्। एतावन्ति दिनानि अहं किङ्कर्तव्यतामूढः आसम्। मां क्षाम्यतु इति उक्तवान्। तदा विदुरः उक्तवान्, भवतः आज्ञानुसारम् अहम् आगतवान् अस्मि। अहं भवन्तं हितवचनानि एव उक्तवान्। मम दृष्ट्या तु पाण्डवाः भवन्तः च समानाः एव। पाण्डवाः तु शोचनीयस्थितौ सन्ति। अतः तेषु मम करुणा अस्ति। एतत् अनुचितं न इत्येव मम अभिप्रायः इति। विदुरस्य पुनरागमनेन दिग्भ्रान्तः दुर्योधनः कर्णं, शकुनिं, दुःशासनं च आहूय विदुरः प्रत्यागतवान् अस्ति। सः पाण्डवपक्षपाती अस्ति। सः मम पितरं कम् अभिप्रायं सूचयति इति अहं न जानामि। यदि पाण्डवाः अपि प्रत्यागमिष्यन्ति तर्हि अहं प्राणत्यागं करिष्यामि इति उक्तवान्। तदा शकुनिः दुर्योधनम् उक्तवान्, मूर्खः इव मा वदतु। भवतः पिता आह्वयति चेदपि पाण्डवाः न आगमिष्यन्ति। कदाचित् आगमिष्यन्ति चेत् पुनः द्यूतक्रीडायां तेषां पराजयं करिष्यामः इति। शकुनेः एतत् वचनं दुर्योधनाय न अरोचत। एतज्जानन् कर्णः शकुनिं, दुःशासनं च उक्तवान्, वयम् इदानीं सज्जतां कृत्वा अरण्ये स्थितान् पाण्डवान् मारयित्वा आगमिष्यामः। यावत् पाण्डवाः जीवन्ति तावत् ते अस्माकं शत्रवः एव। अतः इदानीम् एव ते जेतव्याः इति। एतस्मात् वचनात् सर्वे सन्तुष्टाः अभवन्। ते निर्णीतवन्तः यत् सैन्यं स्वीकृत्य गत्वा पाण्डवैः सह युद्धं करणीयम् इति। तस्मिन् समये एव व्यासः धृतराष्ट्रस्य समीपम् आगत्य, दुर्योधनादयः द्यूते पाण्डवान् पराजित्य वनवासार्थं यत् प्रेषितवन्तः तत् उचितं न इति मम भाति। अन्यच्च इदानीं पुनः ते युद्धार्थं प्रस्थिताः सन्ति। ते तथा गच्छन्ति चेदपि
किमपि प्रयोजनं न भवति। अतः भवान् इदानीम् एव गत्वा तान् निवारयतु। भवान् द्रोणः, भीष्मः, विदुरः इत्यादयः सन्ति चेदपि ते किमर्थम् एवम् अधर्मम् आचरन्ति? अधार्मिकव्यवहारः प्रयत्नेन निवारणीयः इति उक्तवान्। तदा धृतराष्ट्रः, महानुभाव, युद्धवार्ता तु मया न ज्ञाता एव, परन्तु पुत्रव्यामोहकारणतः अहं दुर्योधनम् अवरोधुं न शक्नोमि। भवान् एव तं हितवचनं वदतु इति उक्तवान्। इदानीं मया गन्तव्यम् अस्ति। अत्र मैत्रेयनामकः मुनिः आगमिष्यति। सः भवतः पुत्रम् उपदेष्यति इति उक्त्वा व्यासः ततः गतवान्। व्यासेन यथा उक्तं तथा अल्पे एव काले मैत्रेयमुनिः हस्तिनापुरम् आगतः। धृतराष्ट्रः तं नमस्कृत्य, महात्मन्, भवान् कुतः आगतः इति पृष्टवान्। अहं तीर्थयात्रां कुर्वन् काम्यकवनं गत्वा पाण्डवैः सह कानिचन दिनानि स्थित्वा भवन्तं द्रष्टुम् आगतवान्। पाण्डवाः जटाधारिणः सन्तः वल्कलवस्त्रं धृत्वा कन्दमूलानि खादन्तः कष्टेन अरण्ये जीवनं कुर्वन्तः सन्ति इति उक्तवान् मैत्रेयमुनिः। अनुक्षणम् एव धृतराष्ट्रः, मुनीश्वर, पाण्डवाः कुशलिनः वा? ते नियमोल्लङ्घनविषयं न चिन्तयन्ति खलु इति पृष्टवान्। यस्यां कस्याञ्चित् अपि परिस्थितौ पाण्डवाः नियमबद्धाः एव भवन्ति। तादृशानां विषये भवतः पुत्रः द्रोहं कृतवान्। द्यूतस्य सर्वं वृत्तान्तम् अहं श्रुतवान् अस्मि इति धृतराष्ट्रम् उक्तवान् मैत्रेयमुनिः। पुनः दुर्योधनम् उद्दिश्य, भवतः विवेकः अस्ति चेत् पाण्डवानां स्नेहं सम्पादयतु। काम्यकवने भीमः किम्मीरनामकं राक्षसं मारितवान्। सः बकं जरासन्धं च मारितवान् इत्यंशं भवान् जानाति एव। द्रुपदसदृशाः शूराः पाण्डवैः सह सन्ति। कृष्णः अपि तेषां पक्षे एव अस्ति। तादृशैः सह भवतः विरोधः किमर्थम् इति पृष्टवान्। मैत्रेयस्य वचनं श्रुत्वा दुर्योधनः उपहासपूर्वकं स्वहस्तेन ऊरुं स्पृष्टवान्। हस्तौ उपरि कृत्वा पादस्य अङ्गुष्ठेन भूमिं स्पृष्टवान् च। तद्दृष्ट्वा मैत्रेयः कोपेन, भवतः ऊरुभङ्गं गदया भीमः कुर्यात् इति शापं दत्तवान्। तदा धृतराष्ट्रः सम्भ्रान्तः सन्, मुनीश्वर, मम पुत्रस्य तादृशी दुर्गतिः यथा न भवेत् तथा अनुगृह्णातु कृपया इति प्रार्थितवान्। भवतः पुत्रः पाण्डवैः सह स्नेहेन व्यवहरति चेत् तथा न भविष्यति इति उक्तवान् मैत्रेयमुनिः। किम्मीरं भीमः कथं मारितवान् इति किञ्चित् विवरणं करोतु इति धृतराष्ट्रः मैत्रेयम् उक्तवान्। तदा मैत्रेयः, तत्सर्वम् अहं न वदामि। भवान् विदुरं पृच्छति चेत् सः सर्वं विवृणोति। अहं गमिष्यामि इति वदन् ततः निर्गतवान्। भीमेन किम्मीरः कथं मारितः स्यात् इति चिन्तयन् दुर्योधनः सभामन्दिरतः बहिः गतवान्। अनुवर्तते।